नामलिंगानुशासनं नाम अमरकोशः। वैष्णवी श्रूयते वा? कल्याणी श्रूयते वा? कल्याणी श्रूयते वा? श्रूयते महोदय। यस्य ज्ञानदया सिन्धोरगाधस्यानघा गुणाः सेव्यतामक्षयो धीराः सश्रियै चामृताय च। अथवा रिवर्गः। कल्याणी वदति वा? वदामि। एकं कार्यं कुर्मः। अद्य कल्याणी एका पंक्ति वदतु। समुद्रोब्धिरकूपारः पारावारसरित्पतिः। वैष्णवी एका पंक्ति वदति। तर्हि उभौ अपि एवं पूर्णपंक्ति कथनं कर्तव्यम्। कृपया आरम्भं करोतु कल्याणी। समुद्रोब्धिरकूपारः। समुद्रोब्धिरकूपारः पारावारः सरित्पतिः। उदन्वानुदधिः सिन्धुः सरस्वान् सागरोऽर्णवः। रत्नाकरो जलनिधिर्यादः पतिरपां पतिः। तस्य प्रभेदाः क्षीरोदो लवणोदस्तथा परे। आपस्त्रीभूम्निवार्वारि सलिलं कमलं जलम्। पयः कीलालममृतं जीवनं भुवनं वनम्। कबन्धमुदकं पान्थः पुष्करं सर्वतोमुखम्। कबन्धमुदकं पाथः। कबन्धमुदकं पाथः पुष्करं सर्वतोमुखम्। अम्भोर्नस्तोयपानीयनीरक्षीराम्बुशम्बरम्। कृपीटं काण्डमस्त्री स्याज्जीवनीयं कृशं विषम्। कुशं विषम्। कुशं विषम्। अस्तु।
मेघपुष्पं घनरसस्त्रिषु द्वे आप्यमम्मयम् भङ्गस्तरङ्ग उर्मि भङ्गस्तरङ्ग उर्मिर्वा स्त्रियां वीचि ऊर्निर्वा भङ्गस्तरङ्ग ऊर्मिर्वा स्त्रियां वीचिरथोर्मिषु महत्सूल्लोलकल्लोलौ स्यादावर्तोऽम्भसां भ्रमः पृशन्ति बिन्दुपृशताः पुमांसो विपृशस्त्रियाम् चक्राणि पुटभेदास्युर्भ्रमाश्च जलनिर्गमाः कूलं रोधश्च तीरं च प्रतीरं च तटन्त्रिषु पारावारे परार्वाची तीरे पात्रं तदन्तरम् द्वीपो स्त्रियामन्तरीपं यदन्तर्वारिणस्तटम् तोयोत्थितं तत्पुलिनं सैकतं सिकतामयम् निषद्वरस्तु जम्बालः पङ्को स्त्रीशादकर्दमौ जलोच्छ्वासाः परिवाहाः कूपकास्तु विदारकाः नाव्यन्त्रिलिङ्गं नौतार्ये स्त्रियां नौस्तरणिस्तरिः उडुपं तु प्लवः कोलस्रोतोऽम्बुसरणं स्वतः आतरस्तरपण्यं स्यात् द्रोणी काष्ठाम्बुवाहिनी तां यात्रिकः पोतवणिकर्णधारस्तु नाविकः नियामकाः पोतवाहाः कूपको गुणवृक्षकः नौकादण्डः क्षेपणी स्यादरित्रं केनिपातकः अभ्रिस्त्रीकाष्ठकुद्दालः सेकपात्रं तु सेचनम् यानपात्रं तु पोतोऽब्धि भवेत् त्रिषु समुद्रियम् क्लीबेर्धनावन्नावोर्धे तीतनौकेति नु त्रिषु त्रिष्वागाधात् प्रसन्नोच्छः कलुषोन्नच्छाविलः निम्नं गभीरं गम्भीरमुत्तानं तद्विपर्यये अगाधमतलस्पर्शे कैवर्ते दाशधीवरौ आनायः पुंसि जालं स्याच्छणसूत्रं पवित्रकम् मत्स्याधानी कुवेणी स्याद्बडिशं मत्स्यवेधनम् पृथुरोमा झषो मत्स्यो मीनो वैसारिणोऽण्डजः विसारः शकली चाथ गडकः शकुलार्भकः सहस्रदंष्ट्रः पाठीन उलूपी शिशुकः समौ नलमीनश्चिलिचिमः प्रोष्ठीतुषफरी द्वयोः क्षुद्राण्डमत्स्य सङ्घातः पोताधानमथो झषाः रोहितो मद्गुरशालो राजीवश्च कुलस्तिमिः तिमिङ्गिलादयश्चाथ यादांसि जलजन्तवः तद्भेदाः शिशुमारोद्रशङ्कवो मकरादयः स्यात्कुलीरः कर्कटः कूर्मे कमठकच्छपौ
ग्राहो वहारो नक्रस्तु कुम्भीरोऽथ महीलता गण्डूपदः किञ्चुलको निहाका गोधिका समे रक्तपातु जलौकायां स्त्रियां भूम्निजलौकसः मुक्तास्फोटस्त्रियां शुक्तिः शङ्खः स्यात् कम्बुरस्त्रियौ क्षुद्रशङ्खाः शङ्खनखाः शम्बूका जलशुक्तयः भेके मण्डूकवर्षाभूषालूरप्लवदर्दुराः शिलीगण्डूपदी भेकी वर्षाभ्वी कमठी दुलिः मद्गुरस्य प्रिया शृङ्गी दुर्नामा दीर्घकोशिका जलाशया जलाधारास्तत्रागाधजलो ह्रदः आहावस्तुनिपानं स्यात् उपकूपजलाशये पुंस्येवान्धुः प्रहिः कूप उदपानन्तु पुंसि वा नेमिस्त्रिकास्य वीणाहो मुखबन्धनमस्य यत् पुष्करिण्यान्तु खातं स्यादखातं देवखातकम् पद्माकरस्तडागोस्त्रीकासारः सरसीसरः वेशन्तः पल्वलं चाल्पसरो वापीतु दीर्घिका खेयन्तु परिखाधारः सत्त्वं यत्र धारणं खेयन्तु पारिखाधारः सत्त्वं भसाम् खेयन्तु परिखाधारः सत्त्वं भसां यत्र धारणम् तत्र किम् अस्ति? खेयं परिखा खेयन्तु परिखाधारः तु अंभसां यत्र धारणम् धारः तु धारस्तु इति विसर्ग सकारादेशः। खेयन्तु परिखाधारस्त्वं भसां यत्र धारणम्। अतीव समीचीनम्। स्यादालवालमावालमावापोथ नदी सरित् तरङ्गिणी शैवलिनी तटिनी ह्रादिनी धुनी स्रोतस्वती द्वीपवती स्रवन्ती निम्नगापगा कूलङ्कषा निर्झरिणी रेधा वक्त्रा सरस्वती तत् रोधा वक्त्रा इति स्थापयामः। तत् रेधा नास्ति, तत् करेक्शन् रोधा वक्त्रा सरस्वती गंगा विष्णुपदी जह्नुतनया सुरनिम्नगा भागीरथी त्रिपथगा त्रिस्रोता भीष्मशूरपि कालिंदी सूर्यतनया यमुना शमनस्वसा रेवा तु नर्मदा सोमोद्भवा मेकलकन्यका करतोया सदा नीरा बाहुजा सैतवाहिनी शतदृष्टु शुतुदृश्यात् विपाशा तु विपाट स्त्रियाम् शोणो हिरण्यवाहः स्यात् कुल्याल्पा कृत्रिमा सरित् शरावती वेत्रवती चन्द्रभागा सरस्वती कावेरी सरितोऽन्याश्च सम्भेदः सिन्धुसङ्गमः द्वयोः प्रणाली पयसः पदव्यां त्रिषु तूत्तरौ देविकायां सरैवां च भवेदाविकसारवौ
सौगन्धिकं तु कल्हारं हल्लकं रक्तसन्ध्यकम् स्यादुत्पलं कुवलयमथ नीलाम्बुजन्म च इन्दीवरं च नीलेऽस्मिन् सिते कुमुदकैरवे शालूकमेषां कन्दस्याद्वारिपर्णीतु कुम्भिका जलनीली तु शैवालं शैवलोथ कुमुद्वती कुमुदिन्यां नलिन्यां तु विसिनी पद्मिनी मुखाः वापुंसि पद्मं नलिनमरविन्दं महोत्पलम् सहस्रपत्रं कमलं शतपत्रं कुशेशयम् पङ्केरुहं तामरसं सारसं सरसीरुहम् बिसप्रसूनराजीवपुष्कराम्भोरुहाणि च पुण्डरीकं सिताम्भोजमथ रक्तसरोरुहे रक्तोत्पलं कोकनदं नालो नालमथास्त्रियाम् मृणालं बिसमब्जादिकं कदम्बे षण्डमस्त्रियाम् करहाटशिफाकन्दः किञ्जल्कः केसरोस्त्रियाम् संवर्तिका बीजकोशो वराटकः काण्डसमाप्तिः उक्तं उक्तम् स्वर्व्योमदिक्कालधीशब्दादिसनाट्यकम् पातालभोगिनरकं वारि चैषां च सङ्गतम् इत्यमरसिंहकृतौ नामलिङ्गानुशासने भवती एव समापयतु। इत्यमरसिंहकृतौ नामलिङ्गानुशासने स्वरादिकाण्डः प्रथमः साङ्ग एव समर्थितः। एवं वदतु। इत्यमरसिंहकृतौ नामलिङ्गानुशासने स्वरादिकाण्डः प्रथमः साङ्ग एव समर्थितः। धन्यवादः, अतीव समीचीनतया उक्तम्। इदानीं वारिवर्गस्य अर्थं प्रति गच्छामः। नरकवर्गं ह्यः अस्माभिः समापितम्. We will go for understanding some of the words, meanings of the words in Varivarga. So the first word in Varivarga is Samudra. So he says Samudrobdhirakuparah Paravara Saritpatihi Udanvanudhati Sindhu Saraswan Sagarnavah. Let me ask our Shastri students only. Kalyani, can you tell which are the names for Samudra? Tell the Padacheda, and if there is a special Sakaranta, Hakaranta, you tell. समुद्रः अब्धिः अकूपारः पारावारः सरित्पतिः all akara ending with akara. Patihi is ikara. Ikara. Next line. Udanva anudadhihi. Udanvan. So Udanvan is the Prathama Bhakti. Udanvan udatihi. So Udanvan, what is the Pratipadika? Udanvat. Takarant. Very good. Takaranta Udanvat. Very good. Udanvan. Udanvan udadhihi sindhuhu saraswan sagaraha arnavaha. Saraswan is which anta? Takaranta. Sarasvat. Saraswat. Very good. Next line. Ratnakaraha jalanidhihi yadaha yadahpatihi apampatihi. Yadahpatihi apampatihi. So total how many words? 1, 2, 3, 4, 5, 6, 7, 8, 9, 10, 11, 12, 13, 14, 15. Panchadasha Samudrasya Namani.
सो हा अतीव उत्तमरीत्या उक्तवती। सर्वे इदानीं लिङ्गं किमपि विद्यते वा? कः लिङ्गः सर्वत्र? पुल्लिङ्गः। पुल्लिङ्गः, सर्वं पुल्लिङ्गं। सो Nadi is Strilinga, Samudra is Pullinga. All of us must remember that. Nadi is Strilinga, Samudra is Pullinga. Tasya Prabheda. Next line. तस्य प्रभेदाः क्षीरोदः लवणः। Kshirodaha is there, no? Kshirodaha means Kshirodaha. So Tasya Prabhedaha ityukte Samudrasya Prabhedaha. There are different types of samudra. So you have even in Bhumi also you have Salt Sea, Caspian Sea, Black Sea, Red Sea. Everything is there, no? Like that, there are in this Brahmanda there are 7 types of oceans. That is what he is trying to say. Kshirodaha. Kshirodaha is the Milky Ocean where Bhagavan Vishnu is sleeping. लवणोदः तथा परे आपः तथा परे इति तत्र उक्तं. But what are those 7 types? They didn't tell in Amarakosha. But Kshiroda, Lavanoda, Ikshurasoda. Ikshurasa is sugarcane juice full of Ikshurasoda, Suroda, then Dadimandoda, Swaduda, Gritoda. So these are the other types of oceans. So the sample he gave Kshiroda and Lavanoda. That's all. Now that finished with types of oceans. Now coming to the next line. So Vaishnavi, you can start. Apastri Bhumni Varvari. आपः अप् बहुवचनम्. So apaha, as Vaishnavi says, apaha is nityam bahuvachananta shabda and it is Strilinga. Then what is the anta pratipadika? Pakaranta. So pakaranta Strilingaha ap shabdaha. Can you tell the shabda? अपौ आपः. No, nityam bahuvachananta iti bhavatya eva uktam. Kevalam bahu. आपः आभ्यः आभ्यः आपाम् आप्सु. आपाम् अप्सु. एवं भवति. So आपस्त्री भूम्नि वार्वारि. वार्वारि. सलिलं कमलं जलम. All are in Napunsakalinga, sir. Okay. Next line. पयः कीलालम अमृतम जीवनम भुवनम वनम. पयः is पयस शब्द. Payas shabda. Pullinga or Napumsakalinga? Napumsakalinga, sir. Napumsakalinga. Very good. Sakara. Payaha, payasi, payamsi. Very good. Next. कीलालं नपुंसकलिंगम, अमृतम नपुंसकलिंगम, जीवनम नपुंसकलिंगम, भुवनम नपुंसकलिंगम, वनम also नपुंसकलिंगम. Next line. कबंधम उदकम पाथः पुष्करम सर्वतोमुखम. Pathaha is what? Pullinga or Napumsakalinga? Napumsakalinga, sir. Pathas. Very good. Napumsakalinga. Pathas shabda. Pataha, patasi, patamsi. Next. अम्भः अम्भस् शब्दः. अम्भस् अम्बः. अर्णः केवलम् अर्णः. अर्णः तोयं पानीयं नीरं क्षीरं अम्बु शंबरम. All are in Napumsakalinga, sir. And ambhas and
अर्णसर सकारान्त शब्दस्य मेघ पुष्पम घनरसम, where is it? That is not there. It's मेघ पुष्पम घनरसम, that is there. Okay. Trishu dve मेघ पुष्पम घनरसम. If you till there, we have to take for jala. मेघ पुष्पम घनरसम. So ghanarasaha, that ghanarasaha is there, no? Ghanarasaha is which linga? Pumlinga, sir. Pullinga. Okay. So now how many words for vari? That is for water. $27, sir. 27. Very good. 27 words for vari. Very good. Next, Megha Pushpam Ghanarasam. We will stop here. If there are any doubts, we will go for the questions. Any doubts and questions on these two things, Samudra and Jalam? These two words we learned. Okay, I will. So our Ananta Krishna Mahodaya has given some comments. I just want to read out his comments. Samudraha Pullingaha, Nadi Strilinga, Jalam is Napumsakalinga. This we have to remember. But Ap Shabda is Strilinga and Nityam Bahuvachananta. This Apaha. So that he has given. Okay. Next. Ityamara Simha Krito Namalinga Anushasane Ityatra Krito Va Krite Va Dvavapiva. Oh, that is a good question. Ityamara Simha Krito. Krito, if you take, it means Kriti. Ityamara Simha Krito. Krito is the is correct. That is what I feel, because Amara Simha Kriti is Namalinga Anushasana. It is not Ityamara Simha Krite. Krite we can tell, but Kritau Namalinga Anushasane is better. Dhanyavadaha. So now we will go for the other questions. I will see if I can unmute other people. Geetika. Geetika, you have a question? No, Mahodaya, I wanted to chant Mahodaya. Chant, okay. We will chant tomorrow. I will just take the questions and see if I have time. Okay. Dhanyavadaha. Sushila Subramanian, you have a question? Dhanarasaha, it says pulling plus napumsak, is it so? Dhanarasaha, yes, that is what I was. It may be Lingadvayam. It says pulling plus now. Actually, Megha Pushpam is Napumsakalinga, Ghanarasa is Pullinga. In some of the koshas they have given it as Napumsakalinga, but it has specifically made it Ghanarasaha. Okay, then it is only Pullinga. Pullinga as per Amara Kosha, that is what I think. Even Shira Swami says it as Pullinga. Okay, thank you. Dhanyavada. Sushila Bhagini, Dhanyavadaha. Sriram Karunagaran. नमस्कार महोदय. तत्र आपः स्त्री भूम्नि वार इति अस्ति. वारि इति पदस्य पूर्वं वार इति अस्ति. तत्र वार इति एकं पदं. वाह वारो वारः इति एकं पदम्. अन्तः कः महोदय? रेफान्तः वा? रेपान्त वार शब्द. वार शब्द. अस्तु. तदनन्तरं मेघपुष्पं
घनरसः त्रिषु इति अस्ति त्रिषु इति किं सूचयति तत्र अन्ते पुष्पं घनरसः त्रिषु द्वे इति अस्ति तदेव त्रिषु द्वे आप्यममयं तत्र एकनिमिषं घनरसः घनरसं घनरसा इति भवितुमर्हति वा घनरसः त्रिषु लिङ्गेषु इति अर्थः वा तथा नास्ति दट् जलविकारः आप्यममयं तत् कृपीटं काण्डमस्त्री स्यात्. I have to explain from there. Tomorrow I will explain that. अस्तु धन्यवादः. Tomorrow or next class. Tomorrow there is no class. अन्यत् किमपि अस्ति वा? न महोदय धन्यवादः. धन्यवादः. चित्रा त्यागराजन्. चित्रा भगिनी क्वेश्चन प्रश्नः अस्ति वा? प्लीज अनम्यूट योरसेल्फ. चित्रा भगिनी प्लीज अनम्यूट योरसेल्फ. கேக்குறதா சார் இப்போ? ஓகே ஓகே. இதுல வந்து இந்த ரெண்டு நம்ம விட்டுட்டோமே புஷ்கரம் சர்வதோமுகம். எது சொல்லுங்க? கபந்தம் உதகம் பாதக புஷ்கரம் சர்வதோமுகம். புஷ்கரம் விட்டுட்டோம். புஷ்கரம் வந்து புஷ்கரம் कबंधमुदकं पातः पुष्करम सर्वतोमुखम. It is included in the 27 names. It is included, I think. Yes. Okay, sarvato. It is included in the 27. 27 is it? I mean pushkaram sarvatomukam rendume va? Yes. Okay. Apro ennoda whatever book I have, it says Ganarasa is both in Pullinga as well as in Napumsakalinga. That is what some dictionaries and some say. Okay. We will take it because there may be a prayoga somewhere in Napumsakalinga. So that's why. Okay. Okay, sir. Thank you, sir. Finally, my audio worked on iPad. And I have to laptop. Adu pannanum nanu ipo. Okay, धन्यवाद. अशोक महोदय. हरि ओम महोदय. This how do we define Yadaspati, Apampati? Apampati is clear because Apam means water spati. Yadaspati means what? How do you define that? Yadaspati. Yadav Patirapa. This is for Samudra, right? Yeah. Apampati is clear because Pati of water. That is of course clear. So Yadaha means, what is the meaning of Yadaha? Jala Jantuhu. Jala Jantavaha ye santi te sarve Yadaha iti uchyante. So the living beings which live in water. Oh, I see. Okay. And so they are called as Yadaha. So Yadav Patihi means the supporter of all the living beings in water. Okay, clear. And Paravara, how we define the Paravara? Paravaraha means Paraha. So Paravaraha, Param, it has got limitless end. Paravaraha, that water surface which has got limitless end. Limitless.
Okay. Paravare limitless water. तत्र अविद्यमानः पारः अस्य अस्ति, पारम् आवृणोति, पारः कैन आल्सो पारम् आवृणोति इति पारावारः. Okay. धन्यवाद. धन्यवाद. भरत राव. In Swargavarga, we had this Yadasam Patihi for Varunaha. Now we have Yadav Patihi. Is there any slight difference there in the Prayoga there? Yadasam Patihi versus Yadav Patihi? Yada is Jalajantuhu. Yada is Jalajantuhu. Now, if we go to Yadasam Patihi, what is the line? Yadasam Patihi, right? Yeah, it is Pracheta Varunah Pashi Yadasam Patirap Patihi. So what they have done is their Yadasam Pati is Jalajantunam Patihi. There is a aluk samasa there. So actually there also it is Jalajantunam Patihi only. Yadasam. It may be different shabdas, Yadaha and Yadas. I will just refer and tell you back. But the meaning is same. Varuna is also Jalajantunam Patihi, because Varuna Bhagavan is there inside the ocean and the water. He is called as Yadavpati, and ocean itself is, for us, for Hinduism, everything, nature is also God. Therefore, even ocean is Samudra Raja. That is why Rama worships Samudra when he before he constructs the bridge. All this is there. Astu Mahoday. Dhanyawada. Very good. So these are some of the important things. So there are some chat questions. Many times I don't look at the chat questions. Now since what is Grutuda? Surya Vivekananda Shripad. I'll just see if I can unmute them. Surya Vivekananda Sriprada. Can you ask your question? What is the? I didn't understand what you have typed. Namaskara Mahodaya. Grutoda Padasya Artham. Grutoda. Gruta means ghee. Ghee. Ocean full of gruta. Ghee. Dhanyawada Mahodaya. Paravara. Ananta Krishna Mahodaya says Paravara is further and near the shore, the two banks, that which connects. Samud, all that. Aham Vaktum Ichchami. But your voice will not. 1 minute. I will just try to. Ananta Krishna Mahodaya, can you talk now? Namaskara Mahodaya. Paravara. अन्यः पारा अपि एकवार पारा एकपारा एव समुद्रः अन्यपारं गन्तुं न शक्यः अन्यपारं गन्तुं न शक्यः अस्तु अद्भिः आपस्त्री भूम्नि वार्वारि मया श्रुतम् अब्भिः तत् अद्भिः अद्भ्यः अद्भ्यः अपाम् अप्सु इति रूपाणि अद्भिः एव उक्तवती सा किम् उक्तवती अब्भिः इति उक्तवती वा अस्तु मया श्रुतम् अस्तु अस्तु धन्यवादः थैंक यू फॉर क्लैरिफाइंग अमरसिंहकृतौ स्त्रीलिङ्गः भवति शासनस्तु नपुंसकलिङ्गः अमरसिंहकृतौ
नामलिङ्गानुशासने लिङ्गभेदः अस्ति, अतः तत् प्रश्नः इत्यमरसिंहकृतौ नामलिङ्गानुशासने इत्यत्र कृतौ वा कृते वा द्वावपि वा? कृतौ एव, किमपि दोषः नास्ति। विशेषणं कृत्वा तत्र अमरसिंहकृते भवति। अमरसिंहकृतं नामलिङ्गानुशासनं, सो अमरसिंहकृते नामलिङ्गानुशासने समीचीनं भवति। अमरसिंहकृतिः इति गुणः पूजास्थानं इति वर्तते, अथ यथा विचिन्तयति तदपि समीचीनं भवति। तदपि समीचीनमिति न, इत्यमरसिंहकृतिः इति अस्ति किल, नामलिङ्ग अमरसिंहकृते अमरसिंहकृतौ इत्येव सम्यक् भाति, कृते इति समीचीनतया न भाति। अन्यस्मिन् यस्मिन् कस्मिन् पुस्तके अस्ति वा तत् तादृशं कृते इति? अहं घनरसमिति पाठितः। न एकं प्रथमं अस्य प्रश्नस्य उत्तरं दीयतां महोदय। इत्यमरसिंहकृते इति पुस्तके अस्ति वा कुत्रापि? रङ्गनाथशर्मणः। भवान् पश्यतु, कृतौ इत्येव अस्ति, कृतौ इत्येव अस्ति रङ्गनाथशर्मणां पुस्तके। अस्तु अस्तु, कृतौ इत्येव समीचीनम्। and घनरसमिति पाठितः नपुंसकलिङ्गे। मोनियर् विलियम्स् सेस् द्विलिङ्गकः, पुल्लिङ्ग नपुंसकलिङ्ग। मोनियर् विलियम्स् आप्टे दे विल् से अत्र तात्पर्यं पुल्लिङ्गं तात्पर्यम् अस्ति। बहुशः पुल्लिङ्गशब्दः किमपि कुत्रापि केनापि कविना तत्र नपुंसकलिङ्गे प्रयोगः कृतः स्यात्, अतः तैः स्वीकृतं स्यात्, तावदेव। बट् अमरकोश धन्यवादः। 6th century AD grantha. We should remember that. Okay. Monier Williams is very new. Apte is very new. Vakya. They are doing Vakyana also. They also depend on these only. That is also we can't say. धन्यवादः। धन्यवादः। अस्तु, महान् सन्तोषः। स्वस्ति प्रजाभ्यः परिपालयन्तां न्यायेन मार्गेण महिषाः। गोब्राह्मणेभ्यः शुभमस्तु नित्यं, लोकाः समस्ताः सुखिनो भवन्तु। सर्वेभ्यः राम राम।